सन 1895 यदा एकः भारतीय वैज्ञानिकः स्वप्नं दृष्टवान् जनाः गगने उड्डयिष्यन्ति, तदा जनाः तस्य उपरि उपहासं कृत्वा वदन्ति स्म, भवान् उन्मत्तः इति तु न दृश्यते, किन्तु भवान् उन्मत्तः एव अस्ति। किन्तु सः तथापि स्वकर्मे विश्वासं संस्थाप्य कठोर परिश्रमं कृतवान् एवं भारतीय वेदस्य सहायताय सः विमानं निर्माणमपि कृतवान्। मुम्बै नगर्याः समुद्रतटे तद्विमानं चालितवान् अपि, केवलं न चालितवान्, 1500 फीट उच्चता पर्यन्तं महाशून्यं गतवान् एवं सुरक्षितं विमानं लैंड अपि कृतवान्। एतत् सः अमेरिकायाः विमान निर्माणं कंपनी राइट ब्रदर्स तस्यापि 8 वर्ष पूर्वे कृतवान्, किन्तु तथापि इतिहासे कुत्रापि तस्य नामस्य उल्लेखमेव नास्ति। किन्तु अद्य एतत् कथनस्य समयः समागतः अस्ति यत् विश्वस्य सर्वप्रथमं विमानम् एकः भारतीय वैज्ञानिकः निर्माणं कृतवान् एवं तस्य नाम अस्ति शिवकर बापूजी तलपड़े। जय हिंद, वंदे मातरम्।